सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द। दशकं 96। त्वं हि ब्रह्मैव साक्षात् परमुरुमहिमन्नक्षराणामकारः तारो मन्त्रेषु राज्ञां अनुरसे मुनिषु त्वं भृगुर्नारदोऽपि प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां वैनतेयः नागानामस्यनन्तः सुरसरिदपि च स्रोतसां विश्वमूर्ते। ब्रह्मण्यानां बलिस्त्वं क्रतुषु च जपयज्ञोऽसि वीरेषु पार्थः भक्तानामुद्धवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वं नास्त्यन्तस्त्वद्विभूतेः विकसदतिशयं वस्तु सर्वं त्वमेव त्वं जीवस्त्वं प्रधानं यदिह भवदृते तन्न किञ्चित् प्रपञ्चे। धर्मं वर्णाश्रमाणां श्रुतिपथविहितं त्वत्परत्वेन भक्त्या कुर्वन्तोऽन्तर्विरागे विकसति शनकैः सन्त्यजन्तो लभन्ते। सत्ता स्फूर्तिप्रियत्वात्मकम् अखिलपदार्थेषु भिन्नेष्वभिन्नं निर्मूलं विश्वमूलं परममहमिति त्वद्विबोधं विशुद्धम्। ज्ञानं कर्मापि भक्तिस्त्रितयमिह भवत्प्रापकं तत्र तावद् निर्विण्णानामशेषे विषय इह भवेत् ज्ञानयोगेऽधिकारः। सक्तानां कर्मयोगः त्वयि हि विनिहितः ये तु नात्यन्तसक्ताः नाप्यत्यन्तं विरक्ताः त्वयि च धृतरसाः भक्तियोगो ह्यमीषाम्। ज्ञानं त्वद्भक्ततां वा लघुसुकृतवशात् मर्त्यलोके लभन्ते तस्मात्तत्रैव जन्म स्पृहयति भगवन् नाकगो नारको वा। आविष्टं मां तु दैवाद् भवजलनिधि पोतायिते मर्त्यदेहे त्वं कृत्वा कर्णधारं गुरुमनुगुणवातायितस्तारयेथाः। अव्यक्तं मार्गयन्तः श्रुतिभिरपि नयैः केवलज्ञानलुब्धाः क्लिश्यन्तेऽतीव सिद्धिं बहुतरजनुषाम् अन्त एवाप्नुवन्ति। दूरस्थः कर्मयोगोऽपि च परमफले नन्वयं भक्तियोगः त्वामूलादेव हृद्यः त्वरितमयि भवत्प्रापको वर्धता मे। ज्ञानायैवातयत्नं मुनिरपवदते ब्रह्मतत्त्वं तु शृण्वन् गाढं त्वत्पादभक्तिं शरणमयति यस्तस्य मुक्तिकराग्रे। त्वद्ध्यानेऽपीह तुल्या पुनरसुकरता चित्तचाञ्चल्यहेतोः अभ्यासादाशु शक्यं तदपि वशयितुं त्वत्कृपा चारुताभ्याम्। निर्विण्णकर्ममार्गे खलु विषमतमे त्वत्कथादौ च गाढं जातश्रद्धोऽपि कामान् अयि भुवनपते नैव शक्नोमि हातुं। तद्भूयो निश्चयेन त्वयि निहितमनाः दोषबुद्ध्या भजंस्तान् पुष्णीयां भक्तिमेव त्वयि हृदयगते मङ्क्षुनङ्क्ष्यन्ति सङ्घाः। कश्चित् क्लेशार्जितार्थक्षयविमलमतिर्न्युध्यमानो जनौघैः प्रागेवं प्राह विप्रो न खलु मम जनः कालकर्मग्रहा वा। चेतो मे दुःखहेतुः तदिह गुणगणं भावयत् सर्वकारीत्युक्त्वा शान्तो गतस्त्वां मम च कुरु विभो तादृशीं चित्तशान्तिम्। ऐलप्रागूर्वशीं प्रत्यतिविवशमनाः सेवमानश्चिरन्तां गाढं निर्विद्य भूयो युवति सुखमिदं क्षुद्रमेवेति गायन्। त्वद्भक्तिं प्राप्य पूर्णः सुखतरमचरत् तद्वत् उद्धूतसङ्गं भक्तोतं संक्रिया मां पवनपुरपते हन्त मे रुन्दिरोगान्। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द।